श्रीचन्द्रकवचस्तोत्रम्। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः। श्रीचन्द्रो देवता चन्द्रपेत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशे पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः। प्राणं सपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। उरुतारापतिः पातु मृगाङ्गो जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा। सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः। एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं। यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशे पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः। प्राणं सपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। उरुतारापतिः पातु मृगाङ्गो जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा। सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः। एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं। यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशे पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः। प्राणं सपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। उरुतारापतिः पातु मृगाङ्गो जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा। सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः। एतद्धि कवचं दिव्यं
भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशे पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः। प्राणं सपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। उरु तारापतिः पातु मृगाङ्गो जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा। सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः। एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशे पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः। प्राणं सपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। उरु तारापतिः पातु मृगाङ्गो जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा। सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः। एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशे पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः। प्राणं सपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। उरु तारापतिः पातु मृगाङ्गो जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा। सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः। एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं
वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशे पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्गो जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशे पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्गो जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशे पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्गो जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशे पातु शिरोदेशं
भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्गो जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्गो जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्गो जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः
पातु कंठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्गो जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कंठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्गो जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कंठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्गो जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कंठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो
नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्गूजानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्गूजानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्गूजानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्गूजानुनी सदा
अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्गो जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत् समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरु तारापतिः पातु मृगाङ्गो जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादो विधुः सदा सर्वाण्यानानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्।